प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तानां स्मरे नित्यमायोकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिद्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्ध्यं य पठेन्नरो न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतं जपेत गणपतिस्तोत्रं षडीरुमार्थे फलं लभेत संवत्सरेण सिद्धिं च लभते मातृसंशयाष्टेभ्यो ब्रह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः।